35 स्तबकः ప్రార్థన ఇందువదనా వృత్తం అమ్మవారి మంత్రం. अन्धतमसं च शिविभामविदधाना कान्तिमलमास्य कमलस्य विदधाना अन्धकरविरोधि दयितास्मितलवश्रीर्भातु भुवनस्य सकलस्य कुशलाय। भाहि विविधाकृतिमती द्विजसमूहे पाहि गतिहीनमखिलेश्वरि कुलं नः। देहि बहुकालभजकाय वरमीतं याहि नगनन्दिनि यशः शैवलक्षं मारयति घोरतरपातकसमूहं वर्धयति धर्ममपि शर्मकरमन्ते। किङ्करजनस्य न किमावहति भव्यं शङ्करपुरन्ध्रितवपादपरिचर्या। यस्य मनुजस्य हृदयेऽस्ति सदयेते नाकचरसेव्यमयि पादसरसीजं तं भजति पद्ममुखि पद्मवनवासा। लाभभवने भवतु नामरपुरोधाः। यद्यखिलमुनिगणगीतगुणजालं कालभयहारिकरुणारसमरन्दम् अद्रितनयाङ्घ्रिजलजन्महृदये स्याद् अष्टमगतोऽपि विदधातु रविजह्निं। लेखललनाकचसुमैकृतबलिं ते यो भजति पादघृणिमालिनमनन्ते निस्तरति नूनमयमस्तमितमोहः शोकतिमिरं सकललोकगणमातः। शीतकरदर्पहर वक्त्रजलजाते शीतगिरिनन्दिनि तवाङ्घ्रिजलजातं यस्मरति देवि हृदि विस्मरति सोऽयं विष्टपमशेषमपि कष्टतति मुक्तः। शक्तिरय्यस्य तव पादसरसीजे शक्तिधरमातरनलाक्षगृहनाथे पूर्णशशिजैत्रमुखि पुण्यपुरुषोऽसौ स्वर्णशिखरीव बुधुलोकशरणं स्यात्। वैरिगणनिर्दलनवरगर्गपाणि वाससि पदोर्दशनवाससि च शोणे नेत्रमिष पावकविशेषतलवाटे पापमखिलं जहि मृगाधिपतिकोटे। वेदचय वेदिजनवादविषयस्य प्रीतियुतलोकततिशोकशमनस्य वेदनविवर्जितभटोऽयमहमङ्घ्रे शीतकरपूतधरपुण्यवनिते ते। कार्यमयि मे किमपि कार्यपटुबुद्धेः पादसरसीजयुगलीपरिजनस्य अम्बवदजम्भरिपुगीतगुणजाले शुम्भकुलनाकशरि शम्भुकुलयोषे। त्वं यदि शिलावदयिनो वदसि कृत्यं नास्ति तव राज्यपटुबुद्धिरिति सत्यम्। आदिश यदाधकरणीयकृतिनित्यं राज्ञि भुवनस्य चरणाम्बुरुहभृत्वं पङ्कसु विहाय मनसः कमपि सङ्गं पुत्रधनमिन्द्रजनबान्धववधूषु एष भजते जननि पादजलजन्ते पालयनु मुञ्चनु तवोपरि सभारः। वज्रधरमुख्यसुरसञ्चयकिरीटा स्थापितमहार्घमनिरञ्जितनखाय जीवितमदाय जगदीश्वरि मदीयं पादजलजाय तव पालयनु मावा। देहि जगदीश्वरि नवामधभिलाषं पाहि करुणावति नवाकुलमिदं नः। शूलधरकामिनि सुरासुरनिषेव्यं पादकमलं तव परेण विजहामि। पासि किल पादयुग किञ्जरसमूहं हंसि किल पापततिमापदिनुता त्वं दन्तिवदनप्रसुवदन्तिमतिमन्तो नानृतमिदं भवतु नाखिजनवर्ण्ये। शक्रमुखदेवततिवन्दितविसृष्टे वक्रघनकेशिचरणे तव लुठन्तम्। आपदि निमग्नमिममाश्रितमनाथं नन्दिहयसुन्दरि न पालयसि केन। घोषमयमम्ब विदधाति पदलग्नो नावसि पुराणि किमु नारिबधिरासि। वन्दितुरवृन्दमतिभाषितहृतं वा कर्णयुगलं तव कपालिकुलयोषे। अम्ब भवबिम्बफलकल्परदचेले शम्बर सपत्नबलकारि बहुलीले। प्रागमृतभानुमकुटस्य मदयित्री तं कुरु ततः परमुरीकृतमदर्थं। निर्मलसुधाकर कलाकलितमस्ते धर्मरतपालिनि दयावति नमस्ते। एतमविदेवि चरणाम्बुरुहबन्धुं शीतधरणीधरसुते गमयनान्धुम्। अद्रिकुलपालककुलध्वजपताके भद्रगजगामिनि दरिद्रमयि मत्या। क्षुद्रमिव शोच्यमिममङ्घ्रिजलजातं रुद्रदयिते जननि पाहि न जहीहि। अस्तु तव पादकमले स्थितिरजस्रं नास्ति परदुःखविवशे हृदि तु शान्तिः। अस्तु करुणेयमयमस्तु मतिलोपः कष्टमिदमम्ब मयि भूरि परिशिष्टं। दुःखसुखखेदरहिता न मतिरासीत् साधुखलभेदरहिता न मतिरासीत्। भाग्यमतिमान्यमथवा मम तदेतन् मातरिह सङ्गभजने यदवकाशः। अस्तु मम भेदमतिरस्तु मम पक्षो यत्नपरतास्तु मम मास्तु च विमोक्षः। मोक्षमयि वेद्मि कुलकष्टततिमोक्षं प्रेषय सकृत्तव महेश्वरि कटाक्षं। शाक्वरगणेन मुखरेत्र गणनाथे विष्णुयशशीशवधुजिष्णुमुखवन्द्ये। अम्ब करुणां कुरु शिवङ्करि निरङ्कन् स्वच्छकिरणार्भकविभूषितललाटे। 35 स्तबकं समाप्तम्।